स्वाहा। इदं वरुणाय प्रजापतये स्वाहा। इदं प्रजापतये नवाहुति शिष्टकृतेभ्यो स्वाहा। यथाभूता भोभुरादिनवाहुति देवता यो मे सन्तुष्टाः जजमानानां वरदो भव यस्यार्थे कृतो भव तस्य सन्ति प्रयच्छत होमं गृह्णाति भास्करे तथा भिन्ना भिन्ना न कर्तव्यं पञ्चदेव नमस्तुते पञ्चदेव नमस्तुभ्यं सुप्रीतो या मण्डले यद्यार्थे कृते भुजं तदकार्यं सफलं करोः। गणेश भास्कर विष्णु शिव दुर्गा प्रीत्यार्थे पुष्पांजलि समर्पयामि। ओं गंगणानां त्वा गणपते गुं हवामहे प्रियाणां त्वा प्रियपते गुं हवामहे। सांगपांगाय स्वाहा। ओं आकुष्ठनरसा वर्तमान निवेशनमृतमृतं च हिरण्यनरसा वर्तमान निवेशनमृतमृतं च हिरण्यनरसा स्वाहा। इदं सूर्यनारायणाय ओं स्वाहा। इदं नारायणाय ओं तद्विष्णु परमं पदं सदा पश्यन्ति सूरयः दिविव चतुरागतं स्वासनाय स्वाहा। ओं चतुर्धामृतये स्वाहा। ओं ह्रीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय समराय स्वाहा। स्वस्ति नो हरादिन्द्रं स्वाहा। इदं इन्द्राय ओं दादारविन्दो वितारविन्दं हवे हवे सोम। हरे कृष्णा।